ॐ नमो भगवते वासुदेवाय। अथ द्वादशोऽध्यायः। सूत उवाच। नमो धर्माय महते नमः कृष्णाय वेधसे। ब्राह्मणेभ्यो नमस्कृत्य धर्मान् वक्षे सनातनान्। एतद्वः कथितं विप्रा विष्णोश्चरितमद्भुतं। भवद्वीर्यदहं पृष्टो नराणां पुरुषोचितम्। अत्र संकीर्तितः साक्षात् सर्वपापहरो हरिः नारायणो ऋषिकेशो भगवान् सात्वतां पतिः। अत्र ब्रह्म परं गुह्यं जगतः प्रवाप्ययं ज्ञानं च तदुपाख्यानं प्रोक्तं विज्ञानसंयुतं। भक्तियोगः समाख्यातो वैराग्यं च तदाश्रयं। पारीक्षितमुपाख्यानं नारदाख्यानमेव च। प्रायोपवेशो राजर्षेर्विप्रशापात् परीक्षितः। शुकस्य ब्रह्मऋषभस्य संवादश्च परीक्षितः। योगधारणयोत्क्रान्तिः संवादो नारदाजयोः। अवतारानुगीतं च सर्गः प्राधानिकोग्रतः। विदुरुद्धवसंवादः क्षत्रियमैत्रेययोस्ततः। पुराणसंहिता प्रश्नो महापुरुषसंस्थितिः। ततः प्राकृतिकः सर्गः सप्त वैकृतिकाश्च ये। ततो ब्रह्माण्डसम्भूतिर्वैराजः पुरुषो यतः। कालस्य स्थूलसूक्ष्मस्य गतिः पद्मसमुद्भवः। भुव उद्धरणेम्बोधेर्हिरण्याक्षवदो यथा। ऊर्ध्वतिर्यग्वाक्सर्गो रुद्रसर्गस्तथैव च। अर्धनारीनरस्याथ यतः स्वायम्भुवो मनुः। शतरूपा च या स्त्रीणाम् आद्या प्रकृतिरुत्तमा। सन्तानो धर्मपत्नीनां कर्दमस्य प्रजापतेः। अवतारो भगवतः कपिलस्य महात्मनः। देवहूत्याश्च संवादः कपिलेन च धीमता। नवब्रह्मसमुत्पत्तिर्दक्षयज्ञविनाशनं। ध्रुवस्य चरितं पश्चात् पृथुः प्राचीनवर्षः। नारदस्य च संवादस्ततः प्रियव्रतं द्विजाः। नावेस्ततोऽनुचरितं ऋषभस्य भरतस्य च। द्वीपवर्षसमुद्राणां गिरिनद्यूपवर्णनं। ज्योतिश्चक्रस्य संस्थानं पातालनरकस्थितिः। दक्षजन्मप्रचेतुभ्यस्तत्पुत्रीणां च सन्ततिः। यतो देवासुरनरास्तिर्यं नगखखादयः। त्वाष्ट्रस्य जन्मनिधनं पुत्रयोश्वद्वितेर्द्विजाः। दैत्येश्वरस्य चरितं प्रह्लादस्य महात्मनः। मन्वन्तरानुकथनं गजेन्द्रस्य विमोक्षणं। मन्वन्तरावताराश्च विष्णोर्हयशिरादयः। कौर्मं धान्वन्तरं मात्स्यं वामनं च जगत्पतेः। क्षीरोदामथनं तद्वद् अमृतार्थे दिवौकसाम्। देवासुरमहायुद्धं राजवंशानुकीर्तनम्। इक्ष्वाकुजन्म तद्वंशः सुद्युम्नस्य महात्मनः। ईलोपाख्यानमन्त्रोक्तं तारोपाख्यानमेव च। सूर्यवंशानुकथनं शशादाद्या नृगादयः। सौकन्यं चाथ शतजातिः ककुतिस्थस्य च धीमतः। खट्वाङ्गस्य च मान्धातुः सौवरेः सगरस्य च। रामस्य कौशलेन्द्रस्य चरितं किल्बिषावहम्। निमेरङ्गपरित्यागो जनकानां च सम्भवः। रामस्य भार्गवेन्द्रस्य निःक्षत्रकर्णं भुवः। एलस्य सोमवंशस्य ययातिर्नहुषस्य च। दौश्यन्तेर्भरतस्यापि शन्तनोस्तत्सुतस्य च। जजातिर्ज्येष्ठपुत्रस्य यदुर्वंशोऽनुकीर्तितः। यत्रावतीर्णो भगवान् कृष्णाख्यो जगदीश्वरः। वसुदेवगृहे जन्म ततो वृद्धिश्च गोकुले। तस्य कर्माण्यपाराणि कीर्तितान्यसुरद्विषः।
पूतनासूपयपानं शकटोच्चाटनं शिशोः तृणावर्तस्य निष्पेषस्तथैव बकवत्सयोः धेनुकस्य सहभ्रातुः प्रलम्बस्य च संशयः गोपानां च परित्राणं दावाग्नेः परिसर्पतः दमनं कालियस्याहेर्महाहेर्नन्दमोक्षणं व्रतचर्या तु कन्यानां यत्र तुष्टोच्युतो व्रतैः प्रसादो यज्ञपत्नीभ्यो विप्राणां चानुतापनं गोवर्धनोद्धारणं च शक्रस्य सुरभेरथ यज्ञाभिषेकं कृष्णस्य स्त्रीभिः क्रीडा च रात्रिषु शङ्खचूडस्य दुर्बुद्धिर्बधोरिष्टस्य केशिनः अक्रूरागमनं पश्चात् प्रस्थानं रामकृष्णयोः ब्रजस्त्रीणां विलापश्च मथुरालोकनं ततः गजमुष्टिकचाणूरकंसादीनां च यो वधः मृतस्यानयनं सूनुः पुनः सान्दीपनेर्गुरुः मथुरायां निवसता यदुचक्रस्य यत्प्रियं कृतमुद्धव रामाभ्यां युतेन हरिणा द्विजः जरासन्धसमानीत सैन्यस्य बहुशो वधः घातनं यवनेन्द्रस्य कुशस्थल्या निवेशनम् आदानं पारिजातस्य सुधर्माया सुरालयात् रुक्मिण्या हरणं युद्धे प्रमथ्य दुषतो हरेः हरस्य जिह्रणं युद्धे बाणस्य भुजकृन्तनं प्राग्ज्योतिष्पतिं हत्वा कन्यानां हरणं च यत् चैद्य पौण्ड्रकशाल्वानां दन्तवक्त्रस्य दुर्मतेः शम्बरो द्विविधः पीठो मुरः पञ्चजनादयः माहात्म्यं च वदस्तेषां वाराणस्याश्च दाहनं भारावतरणं भूमिर्निमित्तीकृत्य पाण्डवान् विप्रशापापदेशेन संहारः स्वकुलस्य च उद्धवस्य च संवादो वासुदेवस्य चाद्भुतः यत्रात्मविद्यायाखिला प्रोक्ता धर्मविनिर्णयः ततो मर्त्यपरित्यागो आत्मयोगानुभावतः युगलक्षणवृत्तिश्च कलौ नृणामुपप्लवः चतुर्विधश्च प्रलय उत्पत्तिस्त्रिविधा तथा देहत्यागश्च राजर्षिर्विष्णुरातस्य धीमतः शाखाप्रणयनं ऋषयैर्मार्कण्डेयस्य सत्कथा महापुरुष विन्यासः सूर्यस्य जगदात्मनः इति चोक्तं द्विजश्रेष्ठा यत्पृष्टोऽहमिहास्मि वः लीलावतारकर्माणि कीर्तितानि सर्वशः पतितः स्खलितश्चार्तः चित्वा वा विवशो ब्रुवन् हरये नमः इत्युच्चैर्मुच्यते सर्वपातकः संकीर्तमानो भगवानन्दः श्रुतानुभावो व्यसनं हि पुंसां प्रविश्य चित्तं विदुनोत्यशेषं यथा तमोर्को भ्रमीवातिवादः मृषागिरस्ताय सतीरसत्कथा न कथ्यते यद्भगवानधोक्षजः तदेव सत्यं तदुहैव मङ्गलं तदेव पुण्यं भगवद्गुणोदयं तदेव रम्यं रुचिरं नवं नवं तदेव शश्वन्मनसो महोत्सवं तदेव शोकार्णवशोषणं नृणां यदुत्तमश्लोकयशोऽनुगीयते न तद्वचश्चित्रपदं हरेर्यशो जगत्पवित्रं प्रगृणीत करिचित् तद्ध्वांसतीर्थं न तु हंससेवितं यत्राच्युतस्तत्र हि साधवो मलाः स वाग्विसर्गो जनतागसम्प्लवो यस्मिन् प्रतिश्लोकमवद्यवत्यपि नामान्यनन्तस्य यशोऽङ्कितानि यत् शृण्वन्ति गायन्ति गृह्णन्ति साधवः नैष्कर्ममप्यच्युतभाववर्जितं न शोभते ज्ञानमलं निरञ्जनं कुतः पुनः शश्वतभद्रमीश्वरे नैर्पितं कर्म यदप्यनुत्तमं यशश्रियामेव परिश्रमः परो वर्णाश्रमाचारतपः श्रुतादिषु
अविस्मृतिः श्रीधरपादपद्मयोर्गुणानुवादो श्रवणादिभिर्हरे अविस्मृतिः कृष्णपदारविन्दयो क्षिणोत्यभद्राणि समं तनोति च सत्त्वस्य शुद्धिं परमात्मभक्तिं ज्ञानं च विज्ञानविरागयुक्तं यूयं दुजाग्रयावत भूरिभागा यच्छश्वदात्मन्यखिलात्मभूतं नारायणं देवमदेवमीशमजस्रभावा भजता विवेश्य अहं च संस्मारितो आत्मतत्त्वं श्रुतं पुरा मे परमर्षिभक्त्रात् प्रायोपवेशे नृपतेः परीक्षितः सदस्य ऋषीणां महतां च शृण्वताम् एतद्वः कथितं विप्राः कथनीयोरुकर्मण महात्म्यं वासुदेवस्य सर्वाशुभविनाशनं य एवं श्रावयन्नित्यं यामक्षणमनन्यधीः श्रद्धावान् योऽनुशृणुयात् पुनात्यात्मानमेव सः द्वादश्याम् एकादश्यां वा शृण्वन्नायुष्यवान् भवेत् पठत्यनश्नुन् प्रयतस्ततो भवत्यपातकी पुष्करे मथुरायां च द्वारवत्यां ये आत्मवान् उपोष्य संहितामेतां पठित्वा मुच्यते भयात् देवता मुनयः सिद्धाः पितरो मनवो नृपाः यच्छन्ति कामान् गृणतः शृण्वतो यस्य कीर्तना ऋचो यजुंषि सामानि द्विजोदित्यानुविन्दते मधुकुल्या घृतकुल्याः पयकुल्याश्च तत्फलं पुराणसंहितामेतामधीत्य प्रयतो द्विजः प्रोक्तं भगवता यत्तु तत्पदं परमं व्रजेत् विप्रोदित्याप्नुयात् प्रज्ञां राजन् यो दधी मेखलां वैश्यो निधिपतित्वं च शूद्रः शुद्धयेत पातकात् कलिमलसंगति कालनोऽखिलेशो हरिरितरत्र न गीयते यवीक्षणं यह तु पुनर्भगवान् शेषमूर्तिः परिपठितो नुपदं कथाप्रसङ्गैः तमहमजमनन्तमात्मतत्त्वं जगदुदयस्थितिसंयमात्मशक्तिं द्युपतिभिरजशक्रशङ्कराद्यैर्दुरवसितस्तवमच्युतं नतोऽस्मि उपचितनवशक्तिभिः स्वात्मन् उपरचितस्थिरजङ्गमालयाय भगवत उपलब्धिमात्रधाम्ने सुरऋषभाय नमः सनातनाय ससुखनिवृतचेतास्तद्विदस्तान्यभावो पजितरुचिरलीलाकृष्टसारस्तदीयं व्यतनुतकृपया यस्तत्त्वदीपं पुराणं तमखिलव्रजनघ्नं व्याससूनुं नतोऽस्मि इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे द्वादशस्कन्धार्थनिरूपणं नाम द्वादशोऽध्यायो। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे।